वेंकटनाथार्य कवितार्केत्री वेदान्ताचार्यामि दत्तां सदा दीर्घमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्याम् शुद्धविज्ञानगणस्वरूपं विज्ञानशान्तदेक्षं दयानिधिं देवतां शिवम् देवं हयग्रीवं प्रपद्ये दिशन्तिमेदेव सदा तुली आदङ्गाञ्चलाक्षाः श्रोत्रं सावधाक्षरान्तिं सरस्वतीं संस्कृतकामदेन गिरीशतोमय कवितार्केन्द्रादित्वाभिमानमुदितया व्याख्यां ग्रन्थरतरसे पुस्तकं सुमिरत् कति फलानि सन्ति सन्ति न is नर्थम ओके कति फलानि सन्ति how are not sorry santi na a r e r kati phalani santi how many fruits are there dato ekam phalam asti okay dve phale stah tri phalani santi okay chatvari phalani santi adana oru palam irikkirathu இரண்டு பழங்கள் இருக்கின்றன மூன்று பழங்கள் இருக்கின்றன நான்கு பழங்கள் இருக்கின்றன ஓகே இதுக்கு क्वेश्चन அப்புறம் கதி இது ஏகம் மித்ரம் द्वे मित्रे वदन्ति कति मित्राणि वदन्ति वदन्ति न स्पीकिंग अर्थம் how many friends are speaking एकं मित्रं वदति न स्पीक्स नर्थम ओके द्वे मित्रे वदतः ओके द्वे मित्रे वदतः त्रीणि मित्राणि वदन्ति ओके चत्वारि मित्राणि वदन्ति क्वेश्चन என்ன कति मित्राणि वदन्ति बदल एकं मित्रं वदति कति मित्राणि वदन्ति द्वे मित्रे वदतः कति मित्राणि वदन्ति त्रीणि मित्राणि वदन्ति कति मित्राणि वदन्ति चत्वारि मित्राणि वदन्ति ओके वा लास्ट कति पात्राणि सन्ति न कति पात्राणि पतन्ति एव पतन्ति कति पात्राणि पतन्ति न விழறதுன்னு அர்த்தம் கீழே விழறதுன்னு அர்த்தம் அதே மாதிரி இதுல இன்னொன்னு சொல்லலாம் கதி பாத்ராணி சந்தி நான் முன்ன இந்த அஸ்தி சஹா சந்தி கொஞ்சம் பிராக்டிஸ் பண்ணனால ரெண்டு क्वेश्चन நான் கொடுக்குறேன் ஏகம் பாத்திரம் பததி அஸ்தி முதல் क्वेश्चनக்கு கதி பாத்ராணி பதந்தி ஏகம் பாத்திரம் பததி कति पात्राणि सन्ति एकं पात्रम् अस्ति ओके वा இது வந்து ரெண்டு ஆன்சர் ரெண்டு क्वेश्चनக்கு ரெண்டு ஆன்சர் द्वे पात्रे पततः द्वे पात्रे स्तः ಇದಕ್ಕೆ कति पात्राणि पतन्ति द्वे पात्रे पततः ओके वा कति पात्राणि सन्ति द्वे पात्रे स्तः आंसर इंगे कति पात्राणि पतन्ति कंदे त्रीणि पात्राणि पतन्ति ओके वा त्रीणि पात्राणि पतन्ति अप्रो कति पात्राणि सन्ति त्रीणि पात्राणि सन्ति इप्पो इंद पतन्तियum सन्तियum कॉमन फॉर 3 and 4 ओके त्रीणि पात्राणि पतन्ति त्रीणि पात्राणि सन्ति चत्वारि पात्राणि पतन्ति चत्वारि पात्राणि सन्ति ओके वा இப்ப படிங்க எல்லாரும் படிங்க அடியன் சுவாமி அத்துலா வாசிக்க ஆரம்பிக்கலாமா கேக்குறதா அடியன்
द्वे फले स्तः सन्ति त्रीणि फलानि सन्ति ಕ್ಷಮಿಕನು ಕಣ ಅತುಲ ಸರಿಯಾಗಿ ಪುರಿಯಿಲ್ಲ ಕಣ ಅಡಿಯ ಸರಿಯಾಗಿ ಪುರಿಯಿಲ್ಲ ಕಣ सन्ति अस्ति कति फलानि सन्ति द्वे फले स्तः कति फलानि सन्ति त्रीणि फलानि सन्ति कति फलानि सन्ति चत्वारि फलानि सन्ति कति मित्राणि वदन्ति एकं मित्रं वदति कति मित्राणि वदन्ति द्वे मित्रे मित्राणि वदन्ति त्रीणि मित्राणि वदन्ति कति मित्राणि वदन्ति चत्वारि मित्राणि वदन्ति कति पात्राणि पतन्ति एकं पात्रं पतति कति पात्राणि पतन्ति द्वे पात्रे पततः कति पात्राणि पतन्ति त्रीणि पात्राणि पतन्ति कति पात्राणि पतन्ति चत्वारि पात्राणि पतन्ति कति फलानि सन्ति एकं फलम् अस्ति कति फलानि सन्ति द्वे फले स्तः कति फलानि सन्ति त्रीणि फलानि सन्ति कति मित्राणि वदन्ति एकं मित्रं वदति कति मित्राणि वदन्ति द्वे मित्रे वदतः कति मित्राणि वदन्ति त्रीणि मित्राणि वदन्ति कति पात्राणि फलन्ति एकं पात्रं पतति कति पात्राणि पतन्ति द्वे पात्रे पततः कति पात्राणि पतन्ति त्रीणि पात्राणि पतन्ति धन्यवाद कति फलानि सन्ति एकं फलम् अस्ति द्वे फले कति फलानि सन्ति द्वे फले स्तः कति फलानि सन्ति त्रीणि फलानि सन्ति कति फलानि सन्ति चत्वारि फलानि सन्ति कति मित्राणि वदन्ति एकं मित्रं वदन्ति कति मित्राणि वदन्ति द्वे मित्रे वदतः कति मित्राणि वदन्ति त्रीणि मित्राणि वदन्ति कति मित्राणि वदन्ति चत्वारि मित्राणि वदन्ति कति पात्राणि पतन्ति एकं पात्रं पतति कति पात्राणि पतन्ति द्वे पात्रे पततः कति पात्राणि पतन्ति त्रीणि पात्राणि पतन्ति कति पात्राणि पतन्ति चत्वारि पात्राणि पतन्ति धन्योऽस्मि कति फलानि सन्ति एकं फलम् अस्ति कति फलानि सन्ति द्वे फले ततः कति फलानि सन्ति त्रीणि फलानि सन्ति
कति फलानि सन्ति चत्वारि फलानि सन्ति कति मित्राणि वदन्ति एकं मित्रं वदति कति मित्राणि वदन्ति द्वे मित्रे वदतः कति मित्राणि वदन्ति त्रीणि मित्राणि वदन्ति कति मित्राणि वदन्ति चत्वारि मित्राणि वदन्ति कति पात्राणि पतन्ति एकं पात्रं पतति कति पात्राणि सन्ति एकं पात्रं अस्ति कति पात्राणि वदन्ति द्वे पात्रे पततः कति पात्राणि सन्ति द्वे पात्रे कति पात्राणि पतन्ति त्रीणि पात्राणि पतन्ति कति पात्राणि सन्ति त्रीणि पात्राणि सन्ति कति पात्राणि पतन्ति चत्वारि पात्राणि पतन्ति कति पात्राणि सन्ति चत्वारि पात्राणि सन्ति अडियन शाश्वत वासिकलांको अडियन कति फलानि सन्ति एकं फलम् अस्ति कति फलानि सन्ति द्वे फले स्तः कति फलानि सन्ति त्रीणि फलानि सन्ति कति फलानि सन्ति चत्वारि फलानि सन्ति कति मित्राणि वदन्ति एकं मित्रं वदति कति मित्राणि वदन्ति द्वे मित्रे वदतः कति मित्राणि वदन्ति त्रीणि मित्राणि वदन्ति कति मित्राणि वदन्ति चत्वारि मित्राणि वदन्ति कति पात्राणि पतन्ति एकं पात्रं पतति कति पात्राणि पतन्ति द्वे पात्रे पततः कति पात्राणि पतन्ति त्रीणि पात्राणि पतन्ति कति पात्राणि पतन्ति चत्वारि पात्राणि पतन्ति कति पात्राणि सन्ति एकं पात्रम् अस्ति कति पात्राणि सन्ति द्वे पात्रे स्तः कति पात्राणि सन्ति त्रीणि पात्राणि सन्ति कति पात्राणि सन्ति चत्वारि पात्राणि सन्ति धन्यवादः अडियन् कति फलानि सन्ति एकं फलम् अस्ति कति फलानि सन्ति द्वे फले स्तः कति फलानि सन्ति त्रीणि फलानि सन्ति कति फलानि सन्ति चत्वारि फलानि सन्ति कति मित्राणि वदन्ति एकं मित्रं वदति कति मित्राणि वदन्ति द्वे मित्रे वदतः कति मित्राणि वदन्ति त्रीणि मित्राणि वदन्ति कति मित्राणि वदन्ति चत्वारि मित्राणि वदन्ति कति पात्रं पतन्ति एकं पात्रं पतति कति पात्राणि पतन्ति द्वे पात्रे पततः कति पात्राणि पतन्ति त्रीणि पात्राणि पतन्ति कति पात्राणि पतन्ति चत्वारि पात्राणि पतन्ति
पठन्ति और पतन्ति स्वामी Again, पठन्ति और पतन्ति then patanti. पठन्ति पठिचुबोधु ओके Okay. ओके कति फलानि सन्ति एकं फलम् अस्ति कति फलानि सन्ति द्वे फले स्तः कति फलानि सन्ति त्रीणि फलानि सन्ति कति फलानि सन्ति चत्वारि फलानि सन्ति कति मित्राणि वदन्ति एकं मित्रं वदति कति मित्राणि वदन्ति द्वे मित्रे वदतः कति मित्राणि वदन्ति त्रीणि मित्राणि वदन्ति कति मित्राणि वदन्ति चत्वारि मित्राणि वदन्ति कति पात्राणि पतन्ति एकं पात्रं पतति कति पात्राणि पतन्ति द्वे पात्रे पततः कति पात्राणि पतन्ति त्रीणि पात्राणि पतन्ति कति पात्राणि पतन्ति चत्वारि पात्राणि पतन्ति कति पात्राणि सन्ति एकं पात्रम् अस्ति कति पात्राणि सन्ति द्वे पात्रे स्तः कति पात्राणि सन्ति त्रीणि पात्राणि सन्ति कति पात्राणि सन्ति चत्वारि पात्राणि सन्ति अडियन् धन्योऽस्मि अडियन् अडियन् कति फलानि सन्ति एकं फलम् अस्ति कति फलानि सन्ति द्वे फले स्तः कति फलानि सन्ति त्रीणि पात्राणि सन्ति कति फलानि सन्ति चत्वारि पात्राणि कति फलानि सन्ति चत्वारि फलानि सन्ति कति मित्राणि वदन्ति एकं मित्रं वदन्ति कति मित्राणि एकं मित्रं वदति नाट् वदन्ति वदति कति मित्राणि वदन्ति द्वे मित्रे वदतः कति मित्राणि वदन्ति त्रीणि मित्राणि वदन्ति कति मित्राणि वदन्ति चत्वारि मित्राणि वदन्ति कति पात्राणि पतन्ति एकं पात्रम् अस्ति कति पात्राणि पतन्ति द्वे पात्रे स्तः कति पात्राणि पतन्ति त्रीणि पात्राणि पतन्ति कति पात्राणि पतन्ति चत्वारि पात्राणि पतन्ति अडियन् धन्योऽस्मि अडियन् श्रीनित्या वासिकलाम कति फलानि सन्ति एकं फलम् अस्ति कति फलानि सन्ति द्वे फले स्तः कति फलानि सन्ति त्रीणि फलानि सन्ति कति फलानि सन्ति चत्वारि फलानि चत्वारि सन्ति कति मित्राणि वदन्ति एकं मित्रं वदति कति मित्राणि वदन्ति द्वे मित्रे वदति कति द्वे मित्रे वदतः कति मित्राणि वदन्ति त्रीणि मित्राणि वदन्तः कति मित्राणि वदन्ति चत्वारि मित्राणि कति पात्राणि पतन्ति कति पात्राणि पतन्ति एकं पात्रं पतति कति पात्राणि पतन्ति द्वे पात्रे पतन्तः कति पात्राणि पतन्ति त्रीणि पात्राणि पतन्ति कति पात्राणि पतन्ति चत्वारि पात्राणि पतन्ति
अडियन् पठनमस्ति இந்த புஸ்தகம் முடிச்சாச்சு. இப்ப இதுதான் படிக்கணும். இந்த படிக்க நான் முடிச்சாச்சு இப்ப எல்லாத்தையுமே. ஏஷः कः एषः गजः एषः किं करोति एषः चरति एषा का एषा धाविका இந்த இதுவரையிலும் படிக்கணும். ரிவிஷன் ஆர்டர் இதுவரையிலும். ஓகே படிக்கணும். एषः कः एषः गजः एषः किं करोति एषः चरति एषा का एषा धाविका एषा किं करोति एषा धावति एषा का एतत् किम् एतत् शकटम् एतत् किं करोति एतत् चलति कः तृणं चरति अश्वः तृणं चरति एषः कः एषः गजः एषः किं करोति एषः चरति एषा का एषा धाविका एषा किं करोति एषा धावति एतत् किम् एतत् शकटम् एतत् किं करोति एतत् चलति कः तृणं चरति अश्वः तृणं चरति जलम् आनयति ललनाचलम् आनयति किम् अधः पतति फलम् अधः पतति अधः एषः कः एषः गजः एषः किं करोति एषः चरति एषा का एषा धाविका एषा किं करोति एषा धावति एतत् किम् एतत् शकटम् एतत् किं करोति एतत् चलति कः तृणं चरति अधः तृणं चरति का जलम् आनयति ललना जलम् आनयति किम् अधः पतति फलम् अधः पतति आनयति कः एषः गजः एषः किं करोति एषः चरति एषा का एषा धाविका एषा किं करोति एषा धावति एतत् किम् एतत् शकटम् एतत् किं करोति एतत् चलति कः तृणं चरति अधः तृणं चरति कः जलम् आनयति ललना जलम् आनयति किम् अधः पतति फलम् अधः पतति धन्यवादः। एषः कः एषः गजः एषः किं करोति एषः चरति एषा का एषा धाविका एषा किं करोति एषा धावति एतत् किम् एतत् शकटम् एतत् किं करोति एतत् चलति कः तृणं चरति अर्ध तृणं चरति अश्वः तृणं चरति
का जलम् आनयति ललना जलम् आनयति किम् अधः पतति फलम् अधः पतति that is meaning धन्योस्मि हरिः श्रेयस् वासिकलामा एषः कः एषः गजः एषः किं करोति एषः चरति एषा का एषा धाविका एषा किं करोति एषा धावति एतत् किम् एतत् शकटम् एतत् किं करोति एतत् चलति कः तृणं चरति कः तृणं चरति अश्वः तृणं चरति का जलम् आनयति ललना जलम् आनयति किम् अधः पतामि फलम् अधः पतति एषः कः एषः गजः एषः किं करोति एषः चरति एषा का एषा धाविका एषा किं करोति एषा धावति एतत् किम् एतत् शकटम् एतत् किं करोति एतत् चलति कः तृणं चरति अश्वः तृणं चरति का जलम् आनयति ललना जलम् आनयति किम् अधः पतति फलम् अधः पतति अडियन् धन्यस्मि अडियन् एषः कः एषः गजः एषः किं करोति एषः चरति एषा का एषा धाविका एषा किं करोति एषा धावति एतत् किम् एतत् शकटम् एतत् किं करोति एतत् चलति कः तृणं चरति अश्वः तृणं चरति का जलम् आनयति ललना जलम् आनयति किम् अधः पतति फलम् अधः पतति धन्यस्मि श्रीनित्य एषः कः एषः गजः एषः किं करति एषः चरति एषा का एषा धाविका एषा किं करोति एषा धावति एतत् किम् एतत् शकटम् एतत् किं करोति एतत् चलति कः तृणं चरति अधः तृणं चरति का जलम् आनयति ललना जलम् आनयति किम् अधः पतति फलम् अधः पतति अडियन् धन्यस्मि अडियन् आनयति न एन्नदु अडियन् आनयति न ब्रिङ्ग् न आनयति ब्रिङ्ग् पतति न कुक्कुल फाल् पतति न फाल् चरति न ग्रेस् ओके चलति न मूव् और वाक् गोன்னு சொன்னாங்க கோன்னு சொல்றதுன்றது இல்ல கோன்னா கச்சதின்ற அர்த்தத்துல வருது கோ அடி நம்ம மூவ்மெண்ட் தான் வந்து சலத்தி டிஸ்கிரைப் பண்றது அடி சலத்தினா மூவிங் அர்த்தம் மூவிங்னு சொல்லலாம் keep moving keep going சொல்றல இல்லையா அது மூவிங் keep moving எஸ் சரி அடுத்தது இது ரெண்டும் படிங்க
गजः कथं चलति गजः मन्दं चलति कच्छपः कथं चलति कच्छपः शनैः चलति अश्वः कथं धावति अश्वः वेगेन धावति अडी कुत्र पडिकणुमाडी कुत्र पडिंग रेंडु पडिंग मेघाः कुत्र वर्षन्ति मेघाः नीचैः वर्षन्ति फलानि कुत्र पतन्ति फलानि अधः पतन्ति खगाः कुत्र पतन्ति उत्पतन्ति खगाः उपरि उत्पतन्ति अरे धन्यवादः அடியன் மாதவ் அதுக்கப்புறம் அனந்தன் சேஷ சிவா சொல்லலாமா? गजः कथं चलति गजः मन्दं चलति कच्छपः कथं चलति कच्छपः शनैः चलति अश्वः कथं धावति अश्वः वेगेन धावति मेघाः कुत्र वर्षन्ति मेघाः निजैः वर्षन्ति फलानि कुत्र पतन्ति फलानि अधः पतन्ति कुत्र उत्पतन्ति खगाः उपरि उत्पतन्ति गजः कथं चलति गजः मन्दं चलति कच्छपः कथं चलति कच्छपः शैनः चलति अधः मेघः कुत्र वसन्ति मेघः वसन्ति फलानि कुत्र पतन्ति फलानि अधः पतन्ति खगाः कुत्र उत्पतन्ति खगाः उपरि उत्पतन्ति धन्यवादः அடியனா ஸ்டார்ட்ல கொடுத்துருக்கிற ஆர்டர் படி ஒருத்தர் வாசிக்க ஆரம்பிக்கிறோம். அடியனா ஸ்டார்ட் வாசிக்கலாமா? இப்போ कथं हौ गजः कथं चलति गजः मन्दं चलति कच्छपः कथं चलति कच्छपः शनैः चलति अश्वः कथं धावति अश्वः
वेगेन धावति कृत वेर् मेधाः कृतं वर्षन्ति मेधाः निचैः वर्षन्ति फलानि कृतं पतन्ति फलानि आधाः पतन्ति खगाः कृतम् उत्पतन्ति खगाः उपरि उत्पतन्ति अन्योस्मेरियन् चलति कच्छपः कथं चलति कच्छपः शनैः चलति अश्वः कथं धावति अश्वः वेगेन धावति मेघाः कुत्र वर्षन्ति मेघाः नीचैः वर्षन्ति फलानि कुत्र पतन्ति फलानि अधः पतन्ति खगाः कुत्र उत्पतन्ति खगाः उपरि उत्पतन्ति कथं हौ गजः कथं चलति गजः मन्दं चलति कच्छपः कथं चलति कच्छपः शनैः चलति अश्वः कथं धावति अश्वः वेगेन धावति कुत्र वेर् मेघाः कुत्र वर्षन्ति मेघाः नीचैः वर्षन्ति फलानि कुत्र पतन्ति फलानि अधः पतन्ति खगाः कुत्र उत्पतन्ति खगाः उपरि उत्पतन्ति अडियन् धन्यस्मि अडियन् गजः कथं चलति गजः मन्दं चलति कच्छपः कथं चलति कच्छपः शनैः चलति अश्वः कथं धावति अश्वः वेगेन धावति मेघाः कुत्र वर्षन्ति मेघाः नीचैः वर्षन्ति फलानि कुत्र पतन्ति फलानि अधः पतन्ति खगाः कुत्र तत्पतन्ति खगाः उपरि उत्पतन्ति அடியம்மா ககாஹா ப்ளூரல்ல இருக்கிறதுனால அடியம்மா. அடுத்தது ஸ்ரீ நித்யா வாசிக்கலாமா? कच्छपः कथं चलति कच्छपः शनैः चलति अजः कथं धावति अजः वेगेन धावति मेघः कुत्र वर्षन्ति मेघः नीचैः वर्षन्ति மேகாஹ पतन्ति फलानि अधः पतन्ति खगः कुत्र उत्पतन्ति खगः उपरि उत्पतन्ति सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् सर्वस्तरतु दुर्गाणि सर्वो भद्राणि पश्यतु सर्वकामानवाप्नोतु सर्वत्र नन्दतु ओम शान्ति शान्ति। धन्यवादः। शुभरात्रिः। पुनर्मिलामः।